భగవత శ్రీముఖ పద్మమురంధే పార్థవృత్సదనా భరితానందే. జయ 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 భగవద్గీతే జయ భవబంధమేవావశిష్యతే. భద్రాణి పశ్యంతు మా కచిత్ దుఃఖభావేత్ సర్వస్తరతు దుర్గాణి సర్వే భద్రాణి పశ్యతు సర్వసద్బుద్ధిమాప్నోతు సర్వత్ర నందతు. असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतंगमय. ओम शं नो ओम सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणि नमोस्तुते. नारायण हरि ओम. स्वस्ति न इन्द्रो वृद्धस्रवा स्वस्ति न पूष विश्ववेदः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु. देवीं वाचमदनयन्त देवस्तां विश्वरूपः पशवो वदन्ति स्थानमन्द्रेशमुर्जं दुहानधेनुर्वाघस्मान् नृपसृष्टुतयितु. अयं मुहूर्तः सुमुहूर्तोऽस्तु. शिवो नाम रूपाभ्यां या देवी सर्वमंगला तयो संस्मरणात्वं सां सर्वतो जयमंगलम्. शुक्लां भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये. आ गजानना पद्मार्कं गजानना महर्निशम् अनेकदन्तं भक्तानां वासुदेवाय नमः. प्रद्युम्नाय नमः. अनिरुद्धाय नमः. पुरुषोत्तमाय नमः. मोक्षजाय नमः. नारसिंहाय नमः. अच्युताय नमः. जनार्दनाय नमः. चन्द्राय नमः. हरहे नमः. श्रीकृष्णाय नमो नमः. ॐ उत्तिष्ठन्तु भूतपिशाचः सर्वेति भूमिमारगा एतेषा विरोधेन ब्रह्मकर्म समारभे. ॐ भुः ॐ भुवः ओघुं स्वः ॐ महा ॐ जनः ॐ तपः ओघुं सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्. ॐ आपो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवः सुवरोम् ममोपात्तदुर्दक्षद्भारा श्री परमेश्वरा प्रीत्यर्थं शुभे शोभने मुहूर्तये श्री महाविष्णोराज्ञया प्रवर्तमानस्य आद्य ब्राह्मणा द्वितीय परार्धे श्री श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथम पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोर्दक्षिण दिग्भागे श्रीशैलस्य वायव्य प्रदेशे कृष्णः कावेर्योर्भीमानद्योर्मध्यदेशे शोभनगृहे समस्त देवता पद्म ब्राह्मण सन्निधौ आस्मिन् वर्तमान व्यावहारिक चान्द्रमानेनां श्री विश्वावसुनाम संवत्सरे श्रीमन्महापराभवनाम संवत्सरे उत्तरायणे ग्रीष्म ऋतुः अधिक ज्येष्ठमासे त्रयोदशीः तिथौ कृत्तिका नक्षत्रेः सुकर्मयोगे विष्टिः करणे शुभयोगे शुभकरणा एवं गुणविशेषण विशिष्टायां शुभ तिथौ यजमानस्य गोत्रोद्भव पौरत्व पूर्वोच्चारित संकल्प पूर्णत्व प्राप्त्यर्थं लोककल्याणाभिवृद्ध्यर्थं श्री अधिकमास पुरुषोत्तममास निमित्तार्थेन लोककल्याणार्थं उत्पात्य समस्त दुरितक्षयद्वारा श्री परमेश्वर प्रीत्यर्थं श्री पुरुषोत्तममासे श्री विष्णोः प्रसाद सिद्ध्यर्थं सकलं कुटुंबस्य आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्ष चतुर्विध पुरुषार्थं सिद्ध्यर्थं यजमानस्याः श्रद्धाभक्तिपूर्वकं श्री गणपति पूजनं विष्णु पंचायतन देवता पूजनं श्री विष्णु सहस्रनाम स्तोत्र हवन विधिमहं करिष्ये तदंगलस्याराधनं करिष्ये। कलशं गन्धपुष्पाक्षतैरभ्यर्च कलशस्य मुखे विष्णुः कण्ठे रुद्रसमाश्रिताः मूले तत्र शितो ब्रह्मा मध्ये मातृगणा स्मृतः कुक्षौ तु सागरा सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदोत्तयजुर्वेदा सामवेदो अथर्वणा अङ्गै च सहिता सर्वे कलशाम्बु समाश्रिताः कलशेषु दावती पवित्रे परशिष्यते। उत्कैर्यज्ञ यज्ञेषु वर्धते। आपो वायुगं सर्वं विश्वभूतान्यापः प्राणावा आपः पशवापोन्नमापोऽमृतमापः सम्राडापो विराडापस्वराडापः छन्दागुस्यापो ज्योतिगुस्यापो यजोगुस्यापो सत्यमापा सर्वदेवताः। आपो भोर्भवस्वरापो। ॐ गंगे च यमुने कृष्णे गोदावरी सरस्वती नर्मदे सिन्धु कावेर्योर्जलस्मिन् सन्निधिं गुरु। आयां तूः श्रीमन्महागणाधिपति पूजार्थं मम दुरतक्षीकारका कलशोदकेन पूजः द्रव्याणि सम्प्रोक्षाः दैवमात्मानं च सम्प्रोक्षः। ॐ असुनितेः पुनरस्मासु चक्षुः पुनः प्राणमिहानो देहि भोगम्। योक्पक्सेम सूर्यमुञ्चरन्तामनमते मृडयान स्वस्ति। अमृतं वै प्राणामृतं मापः प्राणानेव यतस्थानमुपह्वयते। स्थिरो भव वरदो भव सुमुखो भव सुप्रसन्नो भव स्थिरासनं गुरु। ॐ गणानां त्वा गणपतिगुं नवामहे कविं कवीनामुपमस्रवस्तवम् ज्येष्ठराजं ब्रह्माणां ब्रह्मणस्पतः आनाश्रुवन्नोतभिः साधनम्। श्रीमहागणाधिपतये नमः। ध्यायामि आवाहयामि स्थापयामि पूजयामि सुवर्णरत्नखचित सिंहासनं समर्पयामि। पादयोः पाद्यं समर्पयामि। हस्तयोरार्घ्यं समर्पयामि। शुद्धाचमनीयं समर्पयामि। ॐ आपो हिष्ठामयो भुवस्तानवूर्जे ददातन महेरणाय चक्षसीं यो वः भाजायते अनहं। ओ सतीरिव मातरः तस्मा आरङ्गमामवो यशक्षयाय जिन्वत आपो जनयताचनः। श्रीमहागणाधिपतये नमः। शुद्धोदकस्नानं समर्पयामि। स्नानानन्तरं शुद्धाचमनीयं समर्पयामि। ॐ अभिवस्त्रा सुवासनाः नृस्याभिदेन सुदूगः पूयमानः अभिचन्द्रा भर्तवेनो हिरण्यवस्वर्णदिनो दैव सोमः। श्रीमहागणाधिपतये नमः। वस्त्रयुग्मं समर्पयामि। तदवावे अक्षतां समर्पयामि। ॐ यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यः सहजं पुरस्ताम् आयुष्यमग्र्यं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः। श्रीमहागणाधिपतये नमः। यज्ञोपवेदार्थम् अक्षताहं समर्पयामि। ॐ गन्धद्वारां दुरादर्शां नित्यपुष्ठां गरिषिणीम् ईश्वरीगुं सर्वभूतानां तामिहोपह्वये श्रियम्। श्रीमहागणाधिपतये नमः। दिव्यश्रीः गन्धं समर्पयामि। ॐ नायने ते परायणे दुर्वारोहन्तु पुष्पणे हृदाश्च पुण्डरीकाणि समुद्रस्य गृहायिमे। श्रीमहागणाधिपतये नमः। नानाविधादि परिमलपत्र पुष्पं समर्पयामि। पुष्पै पूजयामि। ॐ सुमुखाय नमः। एकदन्ताय नमः। ॐ कपिलाय नमः। ॐ गजकर्णकाय नमः। ॐ लम्बोदराय नमः। ॐ विकटाय नमः। ॐ विघ्ननाशाय नमः। ॐ गणाधीपाय नमः। ॐ धूम्रकेतवे नमः। ॐ गणाध्यक्षाय नमः। ॐ भालचन्द्राय नमः। ॐ गजाननाय नमः। ॐ वक्रतुण्डाय नमः। ॐ शूर्पकर्णाय नमः। ॐ हेरम्भाय नमः। ॐ स्कन्दपूर्वजाय नमः। ॐ श्रीगणपतये नमः। षोडशनाम पूजां समर्पयामि। ॐ वनस्पत्योद्भवर्दिव्यर्नानागन्धे सुसंयुक्तः आग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। श्रीमहागणाधिपतये नमः। धूपमाग्रापयामि। धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि। ॐ भोर्भवस्वः तत्सवितोर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सत्यं त्वर्तेन वर्षिञ्चामि। अमृतमस्तु। अमृतो वस्त्रमसि। श्रीगणपतये नमः। नार्केलकर्जूरफलनैवेद्यं समर्पयामि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। मध्य मध्ये पानीयं समर्पयामि। अमृता पिधानमसि। उत्तरा पोषणं समर्पयामि। हस्तप्रक्षालनं समर्पयामि। मुखप्रक्षालनं समर्पयामि। शुद्धाचमनीयं समर्पयामि। आसीदन्तरिक्षं शुष्णोधो समवर्तत पदं पदभ्यां भूमिं विशः तथा लोकाधं अकल्पयन्। वेदाहमेतं पुरुषं महन्तम् आदित्यवर्णं तमसस्तुकारे सर्वाणि रूपाणि विशन्त धीराः नामानि कृत्वा विधान्यवास्ते धाता पुरस्तादुत्तरजायः चक्राः पत्नीवश्चरुतः तमेव विद्वानमृत इव भवति नान्याः पन्था अजानाय विद्यते यज्ञेन यज्ञमयदन्त देवाः तानि धर्माणि प्रगणन्यातं देहः कर्म हिमानः सदन्त यत्र पूर्वे सात्याः सन्ति वीराः अलभ्यं सम्भूतः प्रथमे साक्षरिष्टकर्मणः समवर्तता पदे चतुष्पदे। ॐ शान्ति शान्ति शान्ति। सुखकरितारुतहरता वार्ता विघ्नासी पुरवे पुरवे प्रेम गोपालयति सर्वाणि सुन्दर उषे कंठे जये माळ मुक्ता फळांची जय देव जय देव जय मंगलमूर्ती दर्शन मात्रे मन कामना पूर्ती जय देव रत्नागती तुझ गौरी कुमारा चंदनाचे ओटी कुंकुम केशरा हिरे झळका मुकुट शोभा तोरा ऋणमारी नो गोरे चरणी घालया जय देव जय मंगलमूर्ती दर्शन मात्रे मन कामना पूर्ती जय देव लंबोदर पीतांबर मणिवर वंदना सहस्रवक्र दासरामाचा वात्मा हे सदना मौर्या मंगलमूर्ति मौर्या स्वराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तविमोहितां लोकैकदीपाङ्कुरां श्रीमन्मन्दराक्षलभ्यो ब्रह्मेन्द्रनाथरां विद्यारम्भे वाहे च प्रवेशे निगमे तथा संग्रामे सर्वदश्चैव विघ्नस्तस्य जायते। श्री गणपतये नमः। सुवर्णदिव्यमन्त्रपुष्पं समर्पयामि। आत्मा प्रदक्षिणं नमस्कारान् समर्पयामि। यस्य स्मृत्याचनामोक्तवपूर्णा क्रियादेशहिन्यं सम्पूर्णतां याति सद्भ्यो वन्देतमच्युतं मन्त्रहीनं क्रियाहीनं भक्तिहीनं गणाधिपा यद्भूतमया देवा परिपूर्णं तदस्तु ते। ततो बभूवः या ईशे अस्य द्विपदः चतुष्पद कस्मै देवाय हविषा विधेमः। ॐ येन द्योरुग्रा पृथिवी च दृढा येन स्वः स्तभितं येन नाकः यो अन्तरिक्षे रजसो विमानः कस्मै देवाय हविषा विधेमः। ॐ प्रजापतेन त्वदेतान्यन्यो विश्वा जातानि परिता बभूवः यत्कामस्ते जोमस्तन्नो अस्तु वयं स्याम पतयोरयिनाम्। ॐ स नो बन्धुर्जनिता सविधाता धामानि वेद भुवनानि विश्वा यत्र देवामृतमानशाना श्रुतये धामन्नधैरयन्ता। ॐ अग्नेनया सुपथाराय अस्मान् विश्वानि देव वयुनानि विद्वान् योऽध्यस्मज्ज्वरानमेनो भूयिष्ठां ते नमोक्तिं विधेमः। అనేక శాస్త్రం చెప్పుకున్నాక పురుషోత్తమ వాస్తవంలో పట యాకరతు చేస్తే చాలా పెద్ద పుణ్యం దొరుకుతుందని మనము ఒకటి సంఘము కొన్నేళ్ల సంధి నిర్మాణం చేసినాము. రేపు పూర్ణావతి కూడా ఉన్నది. విశేషమైనది ఏమంటే జీవితం లోపల అధిక మాసంలో ఒకసారి విష్ణుయాగం చేస్తే ఎంత ఫలితం దొరుకుతుందో అంతకంటే డబల్ ఫలితం దొరుకుతుందని చెప్పింది ఉన్నది వేదం లోపల. గరుడ పురాణం అదే చెప్తాడు విష్ణుమూర్తి గరుడుకు. ఏ కరుతు చేయకున్నా అధిక మాసం లోపల యాగ కరుతు అనే చేయాలని చెప్పిండు. ఏ దాన ధర్మాలు చేసే శక్తి లేకున్నా అధిక మాసం లోపల యాగ కరుతువు, గంగా స్నానము, పితృదేవతల మీద దాన ధర్మాలు చేయమని చెప్పింది ఉన్నది. అందుకే మనం అధిక మాసం లోపల లగ్గాలు ముహూర్తాలు ఏం చేయరు. మలమాసం దీని పేరు. అధికం లోపల శుభకార్యాలు ఏం చేయం మనము. భక్తు దేవకార్యం అంటే దేవదర్శన, గంగా స్నానం, యాగము, క్రతు. యాగం అంటే నీకు ఇది విష్ణుయాగం, రుద్రయాగం, చండీ యాగం, గణేష్ యాగం ఇట్లా లోపల ఇది ఒకటి విష్ణుయాగం మహా పెద్దది ఉన్నది. కనుక ఎట్లనో మనం టైం తీసినాము. మీరందరూ ధన్యులు కావాలని మేము కూడా ప్రాధేయపడి యజ్ఞం ఒక 10 నిమిషాల్లో ప్రారంభం చేస్తాము. మా విశ్వాస అన్నల్దాస్ దేవిదాస్ గారు రెండే ముచ్చట చెప్పాలి, సమయం ఎక్కలేదు మనకు. హరి ఓం తత్సత్. హరి ఓం తత్సత్. ఆదౌ దేవకి దేవి గర్భజననం గోపీ గృహే వర్ధనం మాయాపూతన జీవితాపహరణం గోవర్ధనోద్ధారణం కంసచ్ఛేదన కౌరవాదిహననం కుంతీ సుతాపాలనం ఏతద్భాగవత పురాణ కచితం శ్రీకృష్ణాని లీలామృతం. అయితే అధిక మాసం గురించి మా పంతులు గారు చెప్పినట్టు ఇప్పుడు అధిక మాసం లోపల తిథులన్నీ ఎక్కడెక్కడ క్షయమైనాయో అవన్నీ కలిపి ఒక మాసం అవుతుంది. అది 13 మాసాలకు ఒక మాసం పెరిగి అది అధిక మాసం అవుతుంది. ఇట్లనే క్షయమాసం అవుతుంది. అది 12 సంవత్సరాలకు, 16 సంవత్సరాలకు, 20 సంవత్సరాలకు ఒక మాసం మొత్తం పోతుంది. ఆ క్షయాన్ని మాసం అవుతుంది. అట్లా అధిక మాసం, క్షయమాసం, ఈ మలమాసాలు. ఈ మలమాసాల లోపల 12 మాసాలకు 12 దేవతలు ఉన్నారు. కానీ అధిక మాసం లోపల దేవతలు ఎవరంటే 33 దేవతలు. ఆ 33 దేవతల లోపల ఇప్పుడు మేము ఎప్పటికి అనుకుంటాం, కేశవ, నారాయణ, మాధవ, గోవింద, విష్ణు, మధుసూదన, త్రివిక్రమ, వామన, శ్రీధర, ఋషికేశ, పద్మనాభ, దామోదర, సంకర్షణ, వాసుదేవ, ప్రద్యుమ్న, అనిరుద్ధ, పురుషోత్తమ, అధోక్షజ, నారసింహ, అచ్యుత, జనార్దన, ఉపేంద్ర అని ఇట్లా ఇవి 24 కలిపి మళ్ళీ దాని లోపల ఒక 11 పేర్లు కలిపితే లేదా 33 దేవతలు. అవి శ్రీకృష్ణుది ఇది మొత్తం మైన ఆ 10 అవతారాల లోపల పరిపూర్ణమైన అవతారం శ్రీకృష్ణుది. 16 కళలు, రాముని 12 కళలు, పరశురాముని 10 కళలు, వామనుని 6 కళలు, ఇట్లా భగవంతుని వేరే వేరే కళలతోని శ్రీకృష్ణ పరమాత్మ 16 కళలతో వచ్చింది. కాబట్టి అందరూ ఆరాధ్య దేవతలు శ్రీకృష్ణునికి పురుషోత్తముడని అంటారు. ఈ పురుషోత్తమ మాసం లోపల ఒక ప్రత్యేకమైన దేవాలయం ఉన్నది, పురుషోత్తమ అనే క్షేత్రము. మాజలగావ్ నుంచి ఒక 20 కిలోమీటర్ల దూరం ఉన్నది. బార్షి భగవంతు దర్శనం చేసుకొని ఆ పురుషోత్తముంది అప్పుడే దాని ప్రభావం ఉంటుంది. ఇట్లా కడుతుంటే జాతర ఆడ పురుషోత్తమ క్షేత్రము. అయితే ఆ పురుషోత్తముడు అంటే శ్రీకృష్ణుడు. దీని గురించి ఈ నెల లోపల, ఈ మలమాసం లోపల, గ్రహణాల లోపల కానీ, సంక్రాంతుల లోపల కానీ, గ్రహణాల లోపల కానీ, సంక్రాంతుల లోపల కానీ, మలమాసం లోపల కానీ, అధిక మాసం, క్షయమాసం లోపల ఏ ఫలితం ఇస్తారో పంతులు గారు చెప్పినట్టు దానికి 100 గుణ, 100 గుణ అంటే 100 రెట్ల ఫలం దొరుకుతుంది దాన్ని. అందు గురించి దీన్ని మహత్వం ఉన్నది. ఆ భగవంతునే మనము శ్రీకృష్ణునే, ఆ మహావిష్ణునే శ్రీకృష్ణుని రూపం లోపల విష్ణు యాగం ఇది శ్రేష్టం ఉంటుంది దీని లోపల. ఇక నవరాత్రులలో ఇప్పుడు చండీ యాగము, దుర్గా యాగము, తర్వాత మహాశివరాత్రికి శివుని యాగము, ఇట్లా ఏ యాగాలు ఉంటాయో ఇది 3 నెలలకు, 3 సంవత్సరాలకు ఒకసారి అధిక మాసం అవుతుంది. దీని లోపల ఇక వ్రతం ఉన్నది. 33 అంటే 33 దేవతల ప్రతీతని 33 బ్రాహ్మణులకు జోడీలతో భోజనాలు పెట్టేది ఒక సంప్రదాయం వచ్చింది ఉన్నది. ఇక అన్ని 33 బత్తీసలు అవి మాతో అయితే ఒక 10-20 కిలోలు పాండురంగం కూడా ఉన్నది కదా, ఇక వస్తూనే ఉంటాయి. అట్లా ఇక రాగి పాత్ర లోపల వేసి ఇట్లా చేసేది వివిధ పద్ధతులు వేరే వేరే సాంప్రదాయ లోపల, మరాఠా లోపల కానీ, మార్వాడి లోపల, అందరి లోపల. అందు గురించి ఈ దానం లోపల ఇప్పుడు యజ్ఞం చేస్తూ రుద్దింది ఏమనుకుంటే ఆ ఫలం దొరుకుతుంది. అది అనుకొని నిష్కామంగా చేసుకునేది. వాచమదనయంత దేవస్తాం విశ్వరూపః పశవో వదంతి స్థానమన్వేషమర్జం దుహానా ధేనురవాఘస్మాన్ నృపసృష్టుతయితో అయం ముహూర్తః సుముహూర్తోస్తు యస్య వో నామ రూపాభ్యాం యా దేవీ సర్వమంగళా తయో సంస్మరణాత్ పుంస్తాం సర్వతో జయమంగళం. శుక్లాం భరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. ఆ గజాననా పద్మార్కం గజాననామహర్నిశం అనేకదంతం భక్తానాం ఏకదంతముపాస్మహే. యత్ర యోగేశ్వరః కృష్ణో యత్ర పార్థో ధనుర్ధర తత్తశ్రేర్విజయోర్భూతిర్ధ్రువాణి తీర్మతీర్మమా స్వమృతే సకల కళ్యాణ భాజనం యత్ర జాయతే పురుషం తమజం నిత్యం ప్రజాపతిం. శరణం హరిం సర్వదా సర్వకార్యేషు నాస్తి శ్యామమంగళం. येषां हृदिस्थो भगवान् मङ्गलायातनं हरि लाभस्तेषां जयस्तेषां गुदस्तेषां पराभव। येषां मिन्दिवरश्यामो हृदयस्थो जनार्दन। आपदामपहर्तारं दातारं सर्वसम्पदा। लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। श्रीलक्ष्मीनारायणाभ्यां नमः। उमा महेश्वराभ्यां नमः। वाणी हिरण्यगर्भाभ्यां नमः। शची पुरन्दराभ्यां नमः। इन्द्राध्यष्टदिक्पालकदेवताभ्यो नमः। अरुन्धती वशिष्ठाभ्यां नमः। सीतारामाभ्यां नमः। माता पितृभ्यां नमः। अग्नये नमः। सर्वेभ्यो महाजनेभ्यो నమః। అందరిగా నీళ్ళు ఉన్నాయా? యజమానుల దగ్గర నీళ్ళు ఉన్నాయా? అందరిగా లేదు, నీళ్ళు ఉన్నాయా? పంతులు గారు అందరి దగ్గర నీళ్ళు ఉన్నాయా? ఇగో ఎడమ చేతితోటి చెంచా తీసుకోవాలి, కుడి చేతిలో నీళ్ళు పోసుకోవాలి, 3 సార్లు నీళ్ళు తాగాలి. ఆచమనం చేయండి, 3 సార్లు నీళ్ళు తాగండి. ఓం కేశవాయ స్వాహ। ఓం నారాయణాయ స్వాహ। ఓం మాధవాయ స్వాహ। 3 సార్లు నీళ్ళు తాగినాక 4వసారి కింద ఇడవాలి. అక్కడ ఇటుక మీద భూమి మీద నీళ్ళు ఇడవాలి. ఒకసారి నీళ్ళు ఇడవండి. ఓం గోవిందాయ నమః, విష్ణవే నమః, మధుసూదనాయ నమః, త్రివిక్రమాయ నమః, వామనాయ నమః, శ్రీధరాయ నమః, ఋషికేశాయ నమః, పద్మనాభాయ నమః, దామోదరాయ నమః, సంకర్షణాయ నమః, వాసుదేవాయ నమః, ప్రద్యుమ్నాయ నమః, అనిరుద్ధాయ నమః, పురుషోత్తమాయ నమః, ఆదోక్షజాయ నమః, నారసింహాయ నమః, అచ్యుతాయ నమః, జనార్దనాయ నమః, ఉపేంద్రాయ నమః, హరహే నమః, శ్రీ కృష్ణాయ నమో నమః। కుడి చేతిలో నీళ్లు తీసుకోవాలి, ఆ నీళ్లు వాసన చూసి కింద ఇడవాలి. కుడి చేతిలో నీళ్లు తీసుకోవాలి, ఆ నీళ్లు తీసుకొని వాసన చూసి కింద ఇడవాలి. ఓం ఉత్తిష్టంతో భూత పిశాచా సర్వే తే భూమి భారకా ఏతేషామ విరోధేన బ్రహ్మకర్మ సమారభే. ప్రాణాయామం చేయాలి, ప్రాణాయామం చేయాలి. కుడి దిక్కు ఇట్లా. ఓం భూ ఓం భవః ఓం స్వాహ ఓం మహ ఓం జనః ఓం తపః ఓం సత్యం ఓం తత్సవితోర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్. ఓం ఆపోర్జ్యోతిరసోమృతం బ్రహ్మ భోర్భవస్వరో. ఒక చేతిలో నీళ్లు కింద ఇడవాలి ఒకసారి. మమోపాత్తదురుదక్షద్ధారా శ్రీ పరమేశ్వర ప్రీత్యర్థం శుభే శోభనే ముహూర్తే శ్రీ మహావిష్ణోరాజ్ఞయా ప్రవర్తమానస్య ఆద్య బ్రహ్మణా ద్వితీయ పరార్ధే శ్వేతవరః కల్పే వైవస్వతమన్వంతరే కలియుగే ప్రథమ పాదే జంబోద్వీపే భరతవర్షే భరతఖండే మేరోర్దక్షిణ దిగ్భాగే శ్రీశైలస్య వాయవ్య ప్రదేశే కృష్ణా గోదావరి కావేర్యోర్భీమా నది మధ్యదేశే శోభనాః శ్రీ పద్మశాలీం సంగమతీరే సమస్త దేవతా పద్మ బ్రాహ్మణ సన్నిధౌ అస్మిన్ వర్తమాన వ్యవహారిక చాంద్రమాణేన శ్రీ పరాభవనామ సంవత్సరే ఉత్తరాయణే గ్రీష్మ ఋతు అధిక జ్యేష్ఠమాసే కృష్ణపక్షే త్రయోదశీ తిథౌ మంధవాసరే శుభనక్షత్రే శుభయోగే శుభకరణ ఏవం గుణ విశేషణ విశిష్టాయాం శుభతిథౌ శ్రీమాన్ మమ. కుడి చేతిలో నీళ్ళు తీసుకోవాలి, కుడి చేతిలో నీళ్ళు తీసుకోవాలి. అందరూ మమ అనండి. మమహ దీనికి సంకల్పం అంటారు. ఇవాళ ఎందు గురించి చేస్తున్నాము, దేని గురించి చేస్తున్నాము అని. ఓం గురుర్బ్రహ్మ గురుర్విష్ణు గురురేవో మహేశ్వర గురుర్ సాక్షాత్ పరబ్రహ్మ తస్మై శ్రీ గురవే నమః. మమ అన్న తర్వాత మీ గోత్రం పేరు తీసుకోండి, అట్లా ఉంటుంది. మీ పేరు తీసుకోండి. ధర్మపత్ని సమేతస్య భార్య ఉన్నోళ్ళు తీసుకొని ధర్మపత్ని, పుత్ర కన్యా మాతాపిత సహకుటుంబ పేరు తీసుకోరి. సహకుటుంబ సహపరివార సమేతస్యాః అనండి. మమ ఉత్పాత్త సమస్త దురితక్షయ ద్వారా శ్రీ పరమేశ్వర ప్రీత్యర్థం శ్రీ పురుషోత్తమ మాసే శ్రీ విష్ణోః ప్రసాద సిద్ధ్యర్థం సకల కుటుంబస్య ఆయురారోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం ధర్మార్థ కామ మోక్ష చతుర్విధ పురుషార్థ సిద్ధ్యర్థం అహం భక్తి శ్రద్ధాపూర్వకం శ్రీ విష్ణు సహస్రనామ స్తోత్ర హవన యజ్ఞ కరిస్తే. కింద ఇడవండి. యజ్ఞం మీద కూర్చున్న వాళ్ళందరూ ఒకసారి ఇక్కడ దిక్కు చూడండి. ఇది అధిక మాసము. అధిక మాసం అంటే జ్యేష్ఠ మాసంలో వచ్చినది అధిక మాసం. మనకు ప్రతి 3 సంవత్సరాలకు వచ్చేది అధిక మాసమే అంటాం. ఇప్పుడు ముందు రాబోయేది చైత్రమాసం. కాబట్టి అధిక మాసంలో ఫలితాలు ఎందుకు ముఖ్యమైనవి? 3 సంవత్సరాలకు ఎందుకు వస్తాయంటే 1 సంవత్సరానికి 10 తిథులు, అంటే 11 తిథులు గ్యాప్ అయితే మనము ప్రతిరోజు మనకెట్లా 24 అవర్స్కు భోజనం కావాలి మనందరికీ, అట్లా భగవంతుని కూడా ప్రతినిత్యము భోగ అంటే అతనికి నైవేద్యం మనము అర్పణం చేయాలి. ఆ నైవేద్యం మనం అతనికి సమర్పించుకునేటప్పుడు ఆ నైవేద్యం అతనికి ఆ తిథులు గాడైనప్పుడు అతనికి దొరకలేవు. కాబట్టి ఆ నైవేద్యం పరిపూర్ణంగా చేయటానికి ఈ అధిక మాసంగా మనకు వస్తుంది. అప్పుడు ఈ అధిక మాసం వచ్చినప్పుడు మనం ఏం చేయాలంటే ఈ అధిక మాసంలో భగవంతునికి ఆ 30 రోజులు మనము అతనికి నైవేద్యము రూపంగా అర్పణం చేయాలి. నైవేద్యంగా రూపంగా మూడు విధానాలు మనం చేయాలి. ఒకటి ఏకభుక్త, మనము రోజుకు ఒకటే పూట భోజనము చేయాలి. ఒక పూట మనం భోజనం చేయాలి, భగవంతునికి ఏడెక్కేయాలి, అంటే నైవేద్యం మనం అతనికి సమర్పణం చేసుకునాలి. రెండోటి, ఇంటికి ఎవరైనా అతిథులకు ప్రతినిత్యము పిలుచుకొని ఒక్కొక్కరికైనా మనము భోజనం పెట్టాలి, అంటే అతను భగవంతుని స్వరూపంగా. ఇదో విధానంగా మనం నైవేద్యం. మూడోటి, మనం ఇంటి అల్లుడు కూతురు వీళ్ళు విష్ణు రూపము లక్ష్మీ రూపం కాబట్టి ఇంటికి అల్లునికి పిలిచి మనము ఈ అధిక మాసంలో భోజనం పెట్టి 33 అనరస్ అంటే మనం అర్షెలు, లేకుంటే అవి లాయలు ఉంటే చూడు బత్తిసలు, అవి మనము వాళ్ళకు పెట్టి రాగి పాత్రలో దీపం ముట్టించి అల్లునికి ఇవ్వాలి. బ్రాహ్మణునికి అల్లుడు లేని వాళ్ళు ఏం చేయాలి? బ్రాహ్మణునికి పిలుచుకునాలి. బ్రాహ్మణుని పిలుచుకొని కూడా ఒక పూట భోజనం పెట్టాలనేది శాస్త్రము. అంటేనే ఈ అధిక మాసంవి ఫలితాలు మనకు దొరుకుతాయి. అందులో యజ్ఞయాగాలు ఇంకా ఎక్కువ ఫలితం. ఎందుకంటే జీవితంలో మనము ఏది కూడా నిస్వార్థంగా చేయలేము. ప్రతి ఒక్క జాగాల భగవంతుని దగ్గర దర్శనానికి వెళ్తే కూడా స్వార్థమే మనకు. శరీరంలో ఏమన్నా అతను ఇవ్వాలి. కొబ్బరికాయ మనం ఇస్తాము, కొండంతా అతనికి అడుగుతాము. కడి చక్కెర వేస్తాము, ఇంట్లో చక్కెర పూత రావాలంటాము. ఇవి భగవంతునికి అడగాలి. అతను ఇవ్వటానికే ఉన్నాడు, మనం తీసుకునేటానికే ఉన్నాం. ఎందుకంటే తల్లిదండ్రి ఎంత కూడా పిల్లల మీద కోపగించినా కూడా పిల్లలకి ఏమైనా తక్కువ పడ్డదంటే వాళ్ళే ఇస్తుంటారు. అట్లా ఈ భగవంతుడు మనకు తల్లిదండ్రి స్వరూపంగా ఉండి మనకు ఇవన్నీ మనకు లభించాలంటే మరి మనం ఏం చేయాలి? ఈ అగ్ని రూపంగా యజ్ఞంలో స్వహాకారం ఏం చేస్తున్నాంలే, ఆ స్వయంగా భగవంతుని దగ్గర వెళ్తుంటుంది. అందుకే అగ్ని కింద ప్రజ్వలితం. ఓం నసోర్మే ప్రాణస్తో, కళ్ళకు అంటించుకోవాలి. ఓం అక్ష్ణోర్మే చక్షురస్తో, చెవులకు అంటించుకోవాలి. ఓం కర్ణయోర్మే శ్రోత్రమస్తో, భుజాలకు అంటించుకోవాలి. ఓం బాహోర్మే బలమస్తో, మోకాళ్ళకు అంటించుకోవాలి. ఓం ఓరోర్మే ఓయస్తో, రెండు చేతులు నీళ్ళు తీసుకోవాలి, ఈ పెనుక వేసుకోవాలి. ఓం అరిష్టాని మే అంగాని తను సన్వామే సంతో. ఇక ఆడ కర్పూరం ఉన్నదా మీ దగ్గర? కర్పూరము చెంచాలో పెట్టుకోవాలి. ఆ కర్పూరం వెలిగించాలి. అమ్మవారు కర్పూరం వెలిగిస్తారు, అయ్యవార్లు యజ్ఞం వెలిగిస్తారు. అమ్మవారు కర్పూరం వెలిగించాలి, అయ్యవారు యజ్ఞం వెలిగించాలి. అందరూ కర్పూరం వెలిగించినాక ఓం స్వాహ ఈ మంత్రం అనుకుంటా యజ్ఞం వెలిగించాలి. ఓం భోర్భవస్వః ఓం భోర్భవస్వరధౌరివ భుమ్నా పృథివీ వరన్న तस्यास्ते पृथिवी देवयजने పృష్ట్యగ్నిమన్నాధమన్నాధ్యాయాదధే. యజ్ఞం వెలిగించిన అందరూ అయ్యవార్లు అక్కడ ఏమైనా తక్కువ ఉంటే చూసుకోరి. మామడాల పంతులు అక్కడ యజ్ఞం వెలిగించండి. ఓం స్వాహ అనాలి. ఓం ఉద్బుద్ధ స్వాగ్నే ప్రతిజాగృహే త్వమిష్టాపూర్తే సఘుం సృజేతామయంచ అస్మిస్తధస్తే అధ్యుత్తరస్మిన్ విశ్వే దేవ యజమానశ్చ సీధత. మేము ఎప్పుడైతే స్వాహ అంటామో అప్పుడు మీరు కూడా మనసులో ఓం స్వాహ ఈ మంత్రం జపించుకుంటా యజ్ఞము ఆహుతి ఇవ్వాలి. ఆహుతి మధ్యాహ్నం నడమెంతలే ఇవ్వాలి. సామగ్రి ఇప్పుడే ఏకూరి అమ్మవారు అయ్యవారి చేతులు పట్టుకోవాలి. ఇప్పుడు భక్త నెయ్యి ఆహుతి పడుతుంది. ఓమయంత యత్మాత్మా జాత వేధ్యస్తే నేధ్యస్వవర్ధస్వ చీతవరదయ చాస్మాన్ ప్రతియావ శివర బ్రహ్మవర్చసే నానాదీన సమేదయ స్వాహ. ఇదమగ్నయే జాత విదసే దన్న మమ. ఓం సమిధాగ్నం వత్సదకృతైర్భోదయతాతిథిం అస్మిన్ హవ్యాజుహోతన. ఓం స్వసమిద్ధాయ చోససీకృతం తీవ్రం జుహోతన అగ్నయే జాత వేదసి స్వాహ. ఇదమగ్నయే జాత విదసే దన్న మమ. గోలి పంతులు యజ్ఞం వెలిగిందా? ఓం అగ్నయే స్వాహ. ఇదమగ్నయే దన్న మమ. ఓం సోమాయ స్వాహ. ఇదం సోమాయ దన్న మమ. ఓం ప్రజాపతయే స్వాహ. ఇదం ప్రజాపతే దన్న మమ. ఓం ఇంద్రాయ స్వాహ. ఇదం ఇంద్రాయ దన్న మమ. ఓం భూరగ్నయే స్వాహ. ఇదమగ్నయే దన్న మమ. ఓం భవర్వాయవే స్వాహ. ఇదం వాయవే దన్న మమ. ఓం స్వరాదిత్యాయ స్వాహ. ఇదమాదిత్యాయ దన్న మమ. ఓం భోర్భవస్వరగ్ని వాయవ్యదితిభ్య స్వాహ. ఇదమగ్ని వాయువ్యాదిత్యేభ్య దన్న మమ. ఓం యదస్య కర్మణో తిరీరీచం యద్భానూనమిహాకరం అగ్నిష్ట శిష్టకృద్భిజ్ఞాత సర్వం శిష్టం సుహృతం కరోతు మే. అగ్నయే శిష్టకృతే సహుతహుతే సర్వప్రాయశ్చిత్తాహుతీనాం కామానాం సముద్రయిత్రయే సర్వాన్నః కామాన్న సముద్రయిత్రయే స్వాహ. ఇదమగ్నయే స్విష్టకృతే దన్ స్వాహ. ప్రజాపతే దన్న మమ. ఓం స్వాహ. ఇదం ప్రజాపతే దన్న మమ. ఓం భోర్భవస్వః ఆగ్నాసి పవసాసోర్జన విషంచన. ఇదమగ్నే పవమానాయ దన్న మమ. ఓం భోర్భవస్వః అగ్నే పవస్వపాస్మే వర్చాసి వీర్యం బభూవ యత్కామస్తు జుహోమస్తన్నో అస్తు వయం శ్యామపతయోరైణాం స్వాహ. ఇదం ప్రజాపతే దన్న మమ. ఓం తన్నో అస్యావశిష్టో అవయక్షణ్ణుర్రాణవీముళకం సర్వోనవీధి స్వాహ. ఇదమగ్నివరుణాభ్యామి దన్న మమ. ఓం ఇమం మే వరుణం హృదయోమధ్యాత్మ త్వామువస్త్రాచికే స్వాహ. ఇదం వరుణాభ్యామి దన్న మమ. ఓం తంతాయామి బ్రహ్మణా వందమనా సదాశాస్త్ర యజమానో అవీర్భిః ఆహేడమాణో వరుణేహ బోదృశం సమన ఆయుః ప్రమోసి స్వాహ. ఇదం వరుణాయ దన్న మమ. పిత్రే విష్ణవే విశ్వేభ్యో దేవేభ్యో మృద్భ్య స్వర్గేభ్య దన్న మమ. ఓం ఆయచ్చాగ్నే సత్వమిత్వా ఆయాసి ఆయానో వయానో దేహి విశ్వగం స్వాహ. ఇదమగ్నే ఐసే దన్న మమ. ఓం ఉధుక్తవర్ణవాస్వస్వదవాధం మధ్యం సతాయః అథా వైమాదిత్యవృతే తవనాథసుదిత్యే స్యామ స్వాహ. ఇదం వరుణాయాదిత్యాయాదిత్యే చైదన్న మమ. ఓం భవతన్నః అగ్నిర్వర్చ జ్యోతిర్వర్చ స్వాహ. ఓం స్వరాధిత్యాయ వ్యానాయ స్వాహ. ఇదమాదిత్యాయ వ్యానాయ దన్న మమ. ఓం భోర్భవస్వరగ్ని వాయవ్యదితేభ్య ప్రాణాపాన వ్యానేభ్య స్వాహ. ఇదమగ్నే వాయువ్యాదిత్యేభ్య ప్రాణాపాన వ్యానేభ్య దన్న మమ. ఓం అపోర్జ్యోతిరసమృతం బ్రహ్మ భూర్భవస్వరం స్వాహ. ఓం మేధాం దేవనాభితో శివాసుదే తయా మామస్మిదాగ్నే మేధావినిం కురుం స్వాహ. ఓం విశ్వాన్ యోధ్యస్మ జోహరానమేనో వయిష్టాం తే నమ భుక్తిం విదేమ స్వాహ. ఇక ఆరంభం అవుతుంది యజ్ఞము. ఓం చిత్తిచ్చ స్వాహ. ఇదం చేత ఇదం నమః. ఓం ఆకుంతం చ స్వాహ. ఇదమాకూతాయ ఇదం నమః. ఓం ఆకుత్తిచ్చ స్వాహ. ఇదమాకూతయ ఇదం నమః. ఓం ఇదం నమః. ఓం దర్శం చ స్వాహ. ఇదం దర్శాయ ఇదం నమః. ఓం పౌర్ణమాసం చ స్వాహ. ఇదం పౌర్ణమసాయ ఇదం నమః. ఓం బృహచ్చ స్వాహ. ఇదం బృహతే ఇదం నమః. ఓం రతంతరచ్చ స్వాహ. రతంతరాయ ఇదం నమః. ఓం ప్రజాపతి జైత్రాయ వృష్ణంద్రియా ప్రధానాం జయేషో తస్మై జాతంతో సర్వాదాన్ హోషో అవియో భవో స్వాహ. ఇదం ప్రజాపతే జయనింద్రాయ ఇదం నమః. ధాయామస్మిన్ కర్మణ్యస్యాం దేవగుత్యాగం స్వాహ. ఇదం భూతానామద్వ్యాగ్నేదన్నమమ. ఓం ఇంద్రో జ్యేష్ఠానామాధిపతి సమాదత్తస్యం బ్రహ్మణ్ణక్షుక్షత్రాయే శ్యామాలస్తస్యాం పురోధాయామస్మిన్ కర్మణ్యస్యాం దేవౌత్యాగం స్వాహ. జ్యేష్ఠానామాధిపతి ఇంద్రాయ ఇదన్నమమ. ఓం యమః పృథివ్యాధిపతి సమాదత్తస్యం బ్రహ్మణ్ణక్షుక్షత్రాయే శ్యామాలస్తస్యాం పురోధాయామస్మిన్ కర్మణ్యస్యాం దేవౌత్యాగం స్వాహ. పృథివ్యాధిపతి యమ. ధాయామస్మిన్ కర్మణ్యస్యాం దేవౌత్యాగం స్వాహ. అంతరిక్షస్యాధిపతి వాయవేదన్నమమ. ఓం సూర్యో దివోధిపతి సమాదత్తస్మిన్ బ్రహ్మణ్యక్షత్రాయే శ్యామాస్తస్యాం పురోధాయామస్మిన్ కర్మణ్యస్యాం దేవౌత్యాగం స్వాహ. ఇదం దివోధిపతి సూర్య నక్షత్రాణామధిపతి చంద్రాయ ఇదన్నమమ. ఓం బృహస్పతి బ్రాహ్మణోధిపతి సమాదత్త ఇదన్నమమ. ఓం వరుణోపమాధిపతి సమాదత్తస్మిన్ బ్రహ్మణ్యక్షత్రాయే శ్యామాస్తస్యాం పురోధాయామస్మిన్ కర్మణ్యస్యాం దేవౌత్యాగం స్వాహ. వరుణాధిపామాయ ఇదన్నమమ. ఓం సముద్రః శ్రుత్యానామాధిపతి సమానతస్మిన్ బ్రహ్మణ్యక్షత్రాయే శ్యామాస్తస్యాం పురోధాయామస్మిన్ కర్మణ్యస్యాం దేవౌత్యాగం స్వాహ. పురోధాయామస్మిన్ కర్మణ్యస్యాం దేవౌత్యాగం స్వాహ. ఔషధానామధి సోమాయ ఇదన్నమమ. ఓం సవితా ప్రసవానామాధిపతి సమాదత్తస్మిన్ బ్రహ్మణ్యక్షత్రాయే శ్యామాస్తస్యాం పురోధాయామస్మిన్ కర్మణ్యస్యాం దేవౌత్యాగం స్వాహ. సవితానామధి ప్రసవాయ ఇదన్నమమ. ఓం రుద్రః పశూనామాధిపతి సమాదత్తస్మిన్ పశునామాధిపతి రుద్రాయ ఇదన్నమమ. ఓం తష్టారూపాణామాధిపతి సమాదత్తస్మిన్ బ్రహ్మణ్యక్షత్రాయే శ్యామాస్తస్యాం నామాధిపతి సమాదత్తస్మిన్ బ్రహ్మణ్యక్షత్రాయే శ్యామాస్తస్యాం పురోధాయామస్మిన్ కర్మణ్యస్యాం దేవ. ఓం గ్లోం గం గణపతయే స్వాహ. ఓం లోం గం గణపతయే స్వాహ. ఓం గ్లోం గం గణపతయే స్వాహ. ఓం లోం గం గణపతయే స్వాహ. ఓం గ్లోం గం గణపతయే. ఓం గం గణపతయే స్వాహ. ఓం గ్లోం గం గణపతయే స్వాహ. ఓం లోం గం గణపతయే స్వాహ. ఓం గ్లోం గం గణపతయే. ఓం అగ్నిమిళే పురోహితం యజ్ఞస్య దేవమృత్విజం హోతారం రత్నదాతమం స్వాహ. ఓం సనాపితేవ సునవే అగ్నే సుపాయనో భవ సచస్వాన స్వస్తయే స్వాహ. ఓం స్వస్తి నో మిమితామశ్వినావగః స్వస్తి దేవ్యాదితిర్రణర్వణः స్వస్తి పూషా అసరో దదాతు నః స్వస్తి ధ్యావా పృథివీ సుచేతున స్వాహ. ఓం స్వస్తయే వాయుముపబ్రవామహే సోమం స్వస్తి భువనస్య స్వతిః బృహస్పతిగం సర్వగణం స్వస్తయే స్వస్తి ఆదిత్యాస భవంతు న స్వాహ. ఓం దేవా స్వస్తయే. ఓం విశ్వే దేవానో అద్యా స్వస్తయే వైశ్వానరో వగ్నే స్వస్తయే దేవా అవంతౌర్వः స్వస్తయే స్వస్తి రుద్రాపాత్వం సాహ స్వాహ. ఓం స్వస్తి మిత్రా వరుణ స్వస్తి పత్తే రేవతి స్వస్తి న ఇంద్రస్యాగ్నిశ్చ స్వస్తి నో అదితే కృతి స్వాహ. ఓం స్వస్తి పంతామనేమ చంద్రమసావివ పునర్అర్ధాగ్నతా జానతా సంగమే మహి స్వాహ. ఓం ఏ దేవానాం యజ్ఞాయజ్ఞిర్యానామనోర్యత్రామృతः రుతజ్ఞः ते नो रासन्तामृगाय मद्यं यों पातं स्वस्तिभिः सदा नः स्वाहा। ॐ येभ्यो माता मन्वत्पिन्वते पयः पीयूषं द्यौरदिते द्रिवर्वाः। उक्त सुष्मान वृषभरा स्वप्न सस्ताम आदित्याम अनुमदा स्वस्थये स्वाहा। ॐ धृतक्षसो अभिन्मयन्तो अरुणामृहद देवासो अमृतत्वामनोषो ज्योतिरताम अयिमाया अनानवसो दिवे वर्षमावस्ते स्वस्तये स्वाहा। ॐ साम्राजो ये सुहृदो यज्ञमायये तदिरादिति दिविक्षयं ताम आविवास नमसा सुहृत्किरिभिर्मोह आदित्याम अदितिं स्वस्तये स्वाहा। ॐ को वः स्तोमं रातदीयं जुषो तदा विश्वे देवासो मनुजोऽन्तृष्टनः को वोऽन्वशमिजाता अरं करद्यो नः पर्षदन्तं पद्म स्वस्तये स्वाहा। ॐ एभ्यो होत्रा प्रथमा माये जयमनोः समेधाग्निर्नमसा सप्तहोत्रवे त आदित्या अवयं शर्म यच्छत सुगानः कर्त सुपता स्वस्तये स्वाहा। ॐ ईशरे भुवनस्य प्रचेतसो विश्वस्य स्थायु जगस्य मनन्तः तेन कृताद्य कृतानि सर्वद्या देवासा विपृता स्वस्तये स्वाहा। ॐ वरेष्वीन्द्रं सुहवम् अवामहे ॐ उचं सुकृतं दैव्यं जनम् अग्निमित्रं वरुणं साधये भगं द्यावा पृथिवी मरुतः स्वस्तये स्वाहा। ॐ सुत्रामाणं पृथिवी द्यामनेहसं सुशर्मानदिन्ति सुपर्णातिथिं देवी नाम स्वस्तिर्माणं सावन्तिमारुहेमा स्वस्तये स्वाहा। ॐ विश्वे यजत्रा अधिवोचतो तये त्रादं धूम्नो धुरेवाय अभिवृतः सत्यया वो देवहुत्या हुइम शृणोतो देवा अवसे स्वस्तये स्वाहा। ॐ अपामे वामपा विश्वमहातुर्वादन्ति दुर्वन्त्रामध्यायतः आरे देवाद्वेषम् अस्मन् पुनेरोराशर्मा यच्छता स्वस्तये स्वाहा। ॐ अरिष्टः समर्थो विश्व एधते प्रजाभिर्जायते धर्मणस्वरी यमादित्यासो नयता सुनीति विरतिर्विश्वानि धृता स्वस्तये स्वाहा। ॐ यं देवासो वदा वाजसा त्वं शूरसातामृतोद्विदेधने प्रातर्यावानं रतमिन्द्रं सानसिस्मः रोहेमा स्वस्तये स्वाहा। ॐ स्वस्ति नः पथ्यासु धन्वसु सप्ससे व्रजने सर्वते स्वस्ति नः पुत्रकृतेषु योनिषु स्वस्तिराये मरतो ददातनः स्वाहा। ॐ स्वस्तिरिद्ध प्रपते श्रेष्ठा ऋक्विन्न सत्त्वेवा वाममेति सा नो अमासो अरण्ये निपातु स्वावेश भवन्तना देवगोपाः स्वाहा। ॐ शीत्वोर्जित्वा वायवस्तदेवो वः सविता प्रार्पयतो श्रेष्ठतमाय कर्मणा आप्यायमग्नया इन्द्राय वाघं प्रजापति रणमिवा आयक्ष्मामावस्थितयीशत माघसंसोद्रवा अस्मिन् गोपतो स्यात् अभिर्यजमानस्य पशून् पाहि स्वाहा। ॐ नो भद्रा क्रतवो यन्तो विश्वत्तो अपरीतास्मो दिवः देवेनो अतः वयं देवानाय प्रनिरञ्जीवसे स्वाहा। रक्षितारो दिवि दिवि स्वाहा। ॐ भद्रं देवानां भद्रा सुमितिरुजयतां देवानागुं संख्यमुपैराति नियोर्ततां देवानागुं संख्यमुपैसीदीमा वयं देवान आयुः प्रतिरन्तु जीवसि स्वाहा। ॐ तमिषाणं जगतस्पते जीवसे ओमये वयं पूषाणो यथा वेद सामसदुहृदे रक्षिता पायुर्दब्ध स्वस्तये स्वाहा। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्योऽरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु स्वाहा। ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यत्राः स्थिरैरङ्गस्तुष्टवाघं स्वस्तनूर्भिर्विसेम देवहितं यदायुः स्वाहा। ॐ अग्न आयाहि वितये गृणानो हव्यदातये निहोता सत्सि बृहषे स्वाहा। ॐ त्वमग्ने यज्ञानागुं होता हित विश्वेशागुं हितः देवैर्भिर्मानुषे जने स्वाहा। ॐ ये त्रिसप्ता पर्यन्ते विश्वरूपाणि बिभ्रतः वाचस्पतिर्बलाः तेषां तन्व अद्य ददातु मे स्वाहा। अधः शान्ति प्रकरणम्। ॐ शं न इन्द्राग्नि भवतामवोऽभि शं न इन्द्रा वरुणा रातहव्या शमिन्द्रा सोमा सुहिताय शंयो शन्न इन्द्रा पूजानुवाजसातौ स्वाहा। ॐ शं नो भगा शमुं नः शं नो सोऽस्तु शं नः पुरन्दे शमु सन्तुरायः शं नः सत्यस संयमस्य शं नो अर्यमणा प्रजातो अस्तु स्वाहा। ॐ शं नो धाता शमो धर्ता नोऽस्तु शं नो होरचि भवतु सदाभिः शं रोदसी बृहति शं नो अद्रिः शं नो देवानां सुहवानि सन्तु स्वाहा। ॐ शं नो अग्निज्योतिरणीको अस्तु शं नो मित्रावरुणावश्विना शमः शं नः सुकृता सुकृतानि सन्तु शं न ईश्वरोऽभिवातु वातः स्वाहा। ॐ शं नो ध्यावा पृथिवीश पूर्वहुतो शमन्तरिक्षियं दृश्येनो अस्तु शं नो ओषधिर्वणिनो भवन्तु शं न रजस्पतिरस्तु जिष्णु स्वाहा। ॐ शं न इन्द्रो वसुर्वेदेव अस्तु शमादित्ये वरुणः शुशंसः शं नो रुद्रो रुद्रोऽभिजराशः शं न त्वष्टाग्नाभिरये शृणोतु स्वाहा। ॐ शं न सोमो भवन्तु ब्रह्म शं नो ग्रावाणः शं सन्तु यज्ञाः शं नः स्वर्णामितयो भवन्तु शं नः प्रस्वः शम्भस्तु वेदिः स्वाहा। ॐ शं नः सूर्यावृक्षसा उदेतु शं न शस्त्रसा त्रिदिशो भवन्तु शं नः पर्वता ध्रुवयो भवन्तु शं नः सिन्धवः शमो सन्त्वापः स्वाहा। ॐ शं नो अदति भवतु व्रतेभिः शं नो भवतु मरुतस्वर्गाः शं नो विष्णुः शं पूषाणस्तु शं नो भवित्रं शंवस्तु वायुः स्वाहा। ॐ शं नो देवः सविता त्रायमाणः शं नो भवन्तु शेषाभिभातिः शं नः पर्जन्यो भवन्तु प्रजाभ्यः शं नो क्षेत्रस्य पतिरस्तु शम्भो स्वाहा। ॐ शं नो देवा विश्वदेवा भवन्तु शं सरस्वती सहवीविरस्तु शमविशाचाः शमुरातिशाचाः शं नो दिव्याः पार्थिवा शं नोऽप्याः स्वाहा। ॐ शं नः सत्यसपततो भवन्तु शं नो अर्वन्ता शं सन्तु गावः शं न रुपवः सुकृतासोऽस्तु शं नो भवन्तु पितरो अवेशो स्वाहा। ॐ शं नो एकाज एकपाददेवोऽस्तु शं नो अहिरुग्न समुद्राः शं नो अपादनदात्पेरुरस्तु शं नः प्रश्ने भवतु देवगोपा स्वाहा। ॐ इन्द्रो विश्वस्य राजते शं नो अस्तु द्विवेदं शं चतुष्पदे स्वाहा। ॐ शं नो वातः पवतागुं शं नस्तसूर्याः शं नः कनिक्रददेवाः पर्जन्यो अभिवर्षतु स्वाहा। ॐ अहानि शं भवन्तो नः शं रात्रि प्रतिधीयतां शं न इन्द्राग्नि भवतामोऽपि शं न इन्द्रावरुणारातहव्यः शं इन्द्रापूषणा वाजसातो शं इन्द्रा सोमासवीताय शं योः स्वाहा। ॐ शं नो देवी रविष्टय आपो भवन्तु पीतये शंयो रविस्रवन्तु नः स्वाहा। ॐ ध्यो शान्तिरन्तरिक्षं शान्ति पृथिवी शान्तिरापा शान्ति रोषधयः शान्तिर्वनस्पतयः शान्तिर्विश्वे देवा शान्ति ब्रह्म शान्ति सर्वगं शान्ति शान्तिरेव शान्ति सामा शान्तिरेधि। ॐ स्वाहा। ॐ तच्छं तच्छर्धुतिर्देवं पुरस्तात् पुश्चरत पश्येम शरदाशतं जीवेम शरदाशतगुं शृणुयाम शरदाशतं पब्रवाम शरदाशतमदिनास्याम शरदाशतं भूयश्च शरदाशतात स्वाहा। ॐ यज्जाग्रतो दुरमतेति देव ततो सुससा तथैवेति दुरङ्गं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु स्वाहा। ओमेन कर्मण्यापसो मनुषिणो यज्ञ कृतवन्त विततेषु धीराः यदपूर्वं यक्षन्तं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु स्वाहा। ॐ यतः प्रज्ञानमतो चेतो धृतिच्च यज्ज्योतिर्नो प्रजासुः यस्मान्न हृते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु स्वाहा। ॐ एनेदं भूतं भवनं भविष्यत परिगृहीतमं ऋतेन सर्वं येन यज्ञस्थायते सप्तहोता तन्मे मनः शिवसङ्कल्प। ॐ वेदा स्वाङ्कुचितो कृष्णो दृढसङ्कर्षणोच्युतः वर्णो वारुणो वृक्षः पुष्कराक्षो मा मनः स्वाहा। ॐ भगवान् महानन्दी वनमाली हलायुध आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तम स्वाहा। ॐ सुधन्वा कण्डमाधरणो द्रविणप्रदः दीव्यासो वाशब्दयोणयः स्वाहा। ॐ त्रिसामा सामगा सामा निर्वाणां भेषजं विषक् सन्न्याचकृष्यम शान्तो निष्ठा शान्ति परायणं स्वाहा। ॐ शुभांग शान्तिदसष्टा कुमुदा कुवलेशः। गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः स्वाहा। ॐ अनिवर्ती निवृत्तात्मा संक्षिप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासा श्रीपति श्रीमतां वरः स्वाहा। ॐ श्रीधः श्रीशा श्रीनिवासा श्रीनिधि श्रीविभावना श्रीधरः श्रीकरः श्रेया श्रीमान् लोकत्रयाश्रयः स्वाहा। ॐ श्वक्षशङ्ग शतानन्दोर्नन्दिर्ज्योतिर्गणेश्वर विजेतात्मा विधेयात्मा सत्कीर्ण चिन्न संशय स्वाहा। ॐ उदीर्ण सर्वदक्षो ननिज शाश्वत स्थिरः भूषयो भूषणो भूतिर्शोक शोकनाशनः स्वाहा। ॐ अर्चिष्मान् अर्चिता कुम्भो विशोद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः स्वाहा। ॐ कालनेमिनः शौर्यशूरः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशहरि स्वाहा। ॐ कामदेवा कामपाला कामेकान्ता कुतागमः अनिर्देशवपुर्विष्णु विरोणन्तो धनञ्जय स्वाहा। ॐ ब्रह्मण्यो ब्रह्मगुरु ब्रह्म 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 विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः स्वाहा। ॐ महाक्रमो महाकर्मा महातेजो महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहवि स्वाहा। ॐ स्तव्यः स्तवप्रियः स्तोतं स्तोता स्तोतारणप्रियः पूर्णपुरीता पुण्यः पुण्यकीर्तिर्नामयः स्वाहा। ॐ मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुर्मनाहविः स्वाहा। ॐ सद्गते सत्कृते सत्ता सद्भूते सत्परायणः शूरसेनो यश्रेष्ठः सन्निवासा सुयामनः स्वाहा। ॐ भूतावासो वासुदेवा सर्वा सुनीलयो नलः दर्पः दर्पदो धृप्तो धुर्धुराथा पराजितः स्वाहा। ॐ विश्वमूर्तिरमामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिर्व्यक्तैः शतमूर्तिर्शताननः स्वाहा। ॐ ऐकोनेकः सवक किं यदत तदमुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः स्वाहा। ॐ सुवर्णवर्णो हेमाङ्गो वराङ्गचन्दनाङ्गदे वीरः विषमः शून्यो घृताशीरचलचल स्वाहा। ॐ अमानि मानदो मान्यो लोकस्वामी त्रिलोकदृक् सुमेधा मेधजो धन्य सप्तमेधा धराधर स्वाहा। ॐ तेजो वृषोदितिधरः सर्वशतां पदां वरः प्रग्रहो निग्रहो व्यग्रहो नैकशृङ्गो गदाग्रय स्वाहा। ॐ चतुर्मूर्तिर्चतुर्बाहुश्चतुर्गुर्व्यूहोश्चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेद विवेकपात् स्वाहा। ॐ समावर्तो निवृत्तात्मा दुर्जयो दुर्तिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः स्वाहा। ॐ शिवाङ्गो लोकसारङ्ग सन्तु सन्तु वर्धनः इन्द्रकर्म महाकर्म कृतकर्म कृतागम स्वाहा। ॐ उद्भवा सुन्दरा सुन्नो रत्नाभो सुलोचना अर्को वाजना शृङ्गी जयन्ता सर्वविजये स्वाहा। ॐ सुवर्णबिन्दुरक्षभ्य सर्ववागीश्वरेश्वरः महांग्रदो महागर्तो महाभूतो महानिधि स्वाहा। ॐ कुमदः कुन्दरा कुन्द पर्जन्य पवनो निलः अमृतांशमृतभो सर्वज्ञ सर्वतोमुखः स्वाहा। ॐ शूलमः सुव्रतः सिद्धः शत्रुशिक्षुत्रतापनः नग्रोधो औधुम्बर अश्वत्थ चाणुरान्ध्र निषूदनः स्वाहा। ॐ सहस्रार्षि सप्त जिह्वा सप्तैद सप्तवाहना अमोद्रिय चिन्तो भयनाशनः स्वाहा। ॐ अनुद्बृहद्घोषः सुलो गुणवृण्णिर्गृहो महान् अद्रुता स्वद्रुता स्वास्य प्रांशो वंशवर्धनः स्वाहा। ॐ भारवृतियोगी योगेश सर्वकामदः आश्रमः क्षमणा क्षमा सपर्णो वायुवाहनः स्वाहा। ॐ धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्तां नियतो यमः स्वाहा। ॐ सत्वान् सात्विक सत्य सत्य धर्मपरायणः अभिप्रायाभिराहोर्या प्रियकृत्कीर्तिवर्धनः स्वाहा। ॐ वियाय सद्गर्तिर्ज्योतिरुचविभु रविर्विलोचना सूर्या सविता रविलोचना स्वाहा। ॐ अनन्ता उद्भुक्ता भगवतो नैकदोऽग्रजः अरविन्न सदा महर्षि लोकाधिष्ठान मधुवतः स्वाहा। ॐ सनातन सनातन कपिला कप्रपयः स्वस्तिदः स्वस्ति कृत् स्वस्ति स्वस्ति वृक् स्वस्ति दक्षिणः स्वाहा। ॐ अरद्रः कुण्डली चक्री विक्रमशासनः शब्दातिगः शब्दसः शिशिरः शर्वरीकरः स्वाहा। ॐ क्रूरः पेशलो दक्षो दक्षिणां क्षमिणां वरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तन स्वाहा। ॐ उत्तरणो दृकृतीयः पुण्यो दुःनाशनः वीरः रक्षण सन्तो जीवन पर्यवस्थितः स्वाहा। ॐ अनन्तरूपोऽनन्तश्रितर्जुतुर्मन्युभयापः चतुरस्थो गभीरात्मा विदिशो व्यादिशो दिश स्वाहा। ॐ अनादिर्भूर्भुवो लक्ष्मी सुवीरोरुषाङ्गदः जननो जन्म जन्मादि भीमो भीम पराक्रमः स्वाहा। ॐ आधार निलयो धाता पुष्पहासा प्रजागरः ऊर्ध्वगः स्वत्वथाचारः प्राणदा प्रणवः प्रणपरः स्वाहा। ॐ प्रमाणं प्राणलीय प्राण प्राण प्राणजीवनः तत्त्वं तत्त्वविवेकात्मा जन्म मृत्यु जरादिगः स्वाहा। ॐ भूर्भुवः स्वस्तस्तारः सविता प्रपितामहः यज्ञो यज्ञ प्रतियज्वाङ्गो यज्ञाङ्गो यज्ञवान् स्वाहा। ॐ यज्ञभृद्यज्ञ कृद्यग्नि यज्ञभुग्यज्ञ साधना यज्ञान्तकृद्यज्ञ गुह्य मन्नाद मन्नाद एव च स्वाहा। ॐ आत्मयोनिं स्वयं जातो वैखाना सामगायनः देवकी नंदनः स्रष्टा क्षितीशा पापनाशन स्वाहा। ॐ शङ्खभृन्नन्दके चक्रे शारङ्गधन्वागधाधरा रथाङ्गपाणिरक्षभ्य सर्वप्राणायुध स्वाहा। ॐ शङ्खभृन्नन्दके चक्रे शारङ्गधन्वागधाधरा रथाङ्गपाणिरक्षभ्य सर्वप्राणायुध स्वाहा। ॐ विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ॐ तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुड प्रचोदयात् स्वाहा। ॐ तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् स्वाहा। ॐ तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुड प्रचोदयात् स्वाहा। ॐ तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् स्वाहा। ॐ तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुड प्रचोदयात् स्वाहा। ॐ तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् स्वाहा। ॐ तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् स्वाहा। ॐ तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् स्वाहा। ॐ तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् स्वाहा। ॐ तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् स्वाहा। ॐ तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् स्वाहा। ॐ तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् स्वाहा। ॐ तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् स्वाहा। ॐ तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् स्वाहा। ॐ तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुड प्रचोदयात् स्वाहा। ॐ तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुड प्रचोदयात् स्वाहा। ॐ तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुड प्रचोदयात् स्वाहा। ॐ तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् स्वाहा। ॐ तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् स्वाहा। ॐ तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुड प्रचोदयात् स्वाहा। ॐ तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुड प्रचोदयात् स्वाहा। इदं गरुडाय तन्न मम। ఇప్పుడు లక్ష్మీ గాయత్రి. ఇప్పుడు ఓం మహాలక్ష్మి స్వాహ అనుకుంటా ఆహుతి ఇవ్వాలి. ఓం మహాలక్ష్మీ చ విద్మహే విష్ణుపత్ని చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్ స్వాహా. ఓం మహాలక్ష్మీ చ విద్మహే విష్ణుపత్ని చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్ స్వాహా. ఓం మహాలక్ష్మీ చ విద్మహే విష్ణుపత్ని చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్ స్వాహా. ఓం మహాలక్ష్మీ చ విద్మహే విష్ణుపత్ని చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్ స్వాహా. ఓం మహాలక్ష్మీ చ విద్మహే విష్ణుపత్ని చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్ స్వాహా. ఓం మహాలక్ష్మీ చ విద్మహే విష్ణుపత్ని చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్ స్వాహా. ఓం మహాలక్ష్మీ చ విద్మహే విష్ణుపత్ని చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్ స్వాహా. ఓం మహాలక్ష్మీ చ విద్మహే విష్ణుపత్ని చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్ స్వాహా. ఓం మహాలక్ష్మీ చ విద్మహే విష్ణుపత్ని చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్ స్వాహా. ఓం మహాలక్ష్మీ చ విద్మహే విష్ణుపత్ని చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్ స్వాహా. ఓం మహాలక్ష్మీ చ విద్మహే విష్ణుపత్ని చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్ స్వాహా. ఓం మహాలక్ష్మీ చ విద్మహే విష్ణుపత్ని చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్ స్వాహా. ఓం మహాలక్ష్మీ చ విద్మహే విష్ణుపత్ని చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్ స్వాహా. ఓం మహాలక్ష్మీ చ విద్మహే విష్ణుపత్ని చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్ స్వాహా. ఓం మహాలక్ష్మీ చ విద్మహే విష్ణుపత్ని చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్ స్వాహా. ఓం మహాలక్ష్మీ చ విద్మహే విష్ణుపత్ని చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్ స్వాహా. ఓం మహాలక్ష్మీ చ విద్మహే విష్ణుపత్ని చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్. మయి దేహి. ఓం ఓం మన్యురసి మన్యురసి మన్యుం మన్యుం మహిదేహి మహిదేహి. ఓం ఓం సహోసి సహోసి సహో నః సుఖేనః సర్వే సంతు సర్వే సంతు నిరామయ నిరామయ సర్వే భద్రాణి పశ్యంతు పశ్యంతు. पूजनीय प्रभो हमारे भाव उज्ज्वल भाव विधे हमारा प्रेम पद विस्तार हो सार्थक प्रत्येक में व्यवहार हो प्रेम रस में तृप्त होकर वंदना हम कर रहे नाथ हरे भक्त जनों के सहारे जो जावे फल पावे दुख विनसे मन का स्वामी दुख विनसे मन का सुख संपत्ति घर आवे कष्ट मिटे तन का ओम जय जगदीश हरे दूजा आस करो सखी ओम जय जगदीश हरे तुम पूर्ण परमात्मा तुम अंतर्यामी स्वामी तुम अंतर्यामी पार ब्रह्म परमेश्वर तुम सबके स्वामी ओम जय जगदीश हरे तुम करुणा ओम जय जगदीश हरे तुम हो एक अगोचर सबके प्राणपति स्वामी सबके प्राणपति। ओम जय जगदीश हरे विषय विकार मिटाओ पाप श्रद्धा भक्ति बढ़ाओ संतन की सेवा ओम जय जगदीश हरे ओम जय कर्पूर गौरम करुणावतारम संसार सारम भुजगेन्द्रहारम सदा वसन्तं हृदयानन्दे भवं भवानी सहितं नमामि। श्रीमहागणपतये वेङ्कटेश्वरदेवता श्रीविष्णुदेवता यज्ञदेवता कर्पूरमङ्गलनादिमङ्गलं समर्पयामि। गोविन्द गोविन्द श्रीनिवास गोविन्द गोविन्द वेङ्कटेश्वर गोविन्द गोविन्द बोला मार्कण्डेय भगवान की जय। आयुरारोग्य वृद्धिरस्तु। कुलदेवता विष्णु भगवान देवता कृपा कटाक्ष सिद्धिरस्तु।